श्री वेंकटाचलयः कमलाकामकपुमान् अभङ्गरविभूतिर्नस्तरगीतमङ्गलम् प्रपद्ये तन्विनिप्रायः श्रीनिवासानकम्पय इक्षुसारस्रवन्त्येव निर्मूर्त्याशङ्करायितम् सभाय नमः। वयं वस्तुतः सर्वेपि धन्यधन्याः। अखिलाण्डकोटिब्रह्माण्डनायकस्य पदपाथोज सन्निधौ विराजमाने वेद विश्वविद्यालये सर्वेपि समवेताः अस्य प्रधानकारणभूताः भवन्ति अस्माकं सर्वेषां गुरुकल्पाः आचार्याः राणीसदाशिवमूर्तिमहोदयाः। किमर्थं वदामि नाम अहर्निशं सेवामहे इति वाक्यं वयं शृणुमः, किन्तु सेवामहे इति बहुवचनं निष्कास्य अहर्निशं सेवे इति तेषामेव भवति। सर्वदा ते एतादृशानि विनूत्नानि कार्याणि कुर्वन्तः बहूनां तावत् प्रोत्साहं ददति। अतः अत्रापि अस्माभिः विश्ववैदिकविज्ञानसम्मेलनमिति अयं कश्चन नूतनः सम्मेलनविषयः भवति। अतः तेषां कृते ते तेषां विषये मया बहु न वक्तव्यं, सर्वे जानन्त्येव। वयं सर्वदा यदा विश्वविद्यालये ते आसन् तस्मिन् समये स्वयं कार्यं कुर्वन्ति, अन्यानपि कारयन्ति। कदाचित् हितं मनोहाय च दुर्लभं वचः इति भवति, किन्तु तत्सर्वं ते न गणयन्ति। करणीयं नाम करणीयं, सर्वे कुर्वन्तु इति। अत्रापि अत्यन्तम् अहं चिन्तयामि, एतादृशं सम्मेलनं बहवः किं कुर्वन्ति, मासत्रयात् पूर्वमेव किमपि किमपि कृत्वा तदर्थं बहु प्रयासं कुर्वन्ति। अहम् अश्रवं केवलम् एकसप्ताहाभ्यन्तरे आचार्याः राणीसदाशिवमूर्तिमहोदयाः स्ट्रक्चर् कृत्वा विशिष्टां तत्र विदुषः आहूय अत्र तावत् विशेषरूपेण उपन्यासादिकं स्थापितवन्तः इति तेभ्यः महोदयेभ्यः आदौ मदीयं तत्र कार्तज्ञं प्रकटय्य आचार्यैः उक्तं 6:00 मया तत्र गन्तव्यमिति। अतः मम विषयः भवति वाल्मीकिरामायणे वनस्पतिविज्ञानमिति। अहं वक्तुं समर्थो वा न वा इत्यत्र ममैव संशयः। किमर्थं नाम आचार्याः राणीसदाशिवमूर्तिमहोदयाः रामायणविषये बहु लोडनं कृतवन्तः। नाम कतिवारं पठितवन्तः इति अहं न जानामि। तत्र भौगोलिकव्यक्तिः नाम बह्व्यः दृष्टयः तत्र सन्ति। तासु ते विशेषरूपेण प्रविष्टवन्तः। तेषां पुरतः मादृशः अन्यः कथं वा तत्र वदेत्। अथापि भगवतः वेङ्कटेश्वरस्य कृपया किञ्चिदिव वक्तुकामः। आदौ अयं विषयः किमर्थं स्वीकृतः, अहं तावत् भीतः। अरे विश्ववैदिकविज्ञानसम्मेलनम् इति, तत्र वेदसम्मेलनं वैदिकसम्मेलनं, वेदसम्मेलनं नास्ति वैदिकसम्मेलनं। वैदिकशब्दस्य नाम अर्थाः के भवन्ति चेत् तत्र बहूनां विषयाणां सङ्ग्रहः आसीत्। अस्तु, अहमपि स्वीकरोमि इति रामायणं स्वीकृतवान्। किमर्थं रामायणं स्वीकृतं नाम वेदवेद्ये परे पुंसि जाते दशरथात्मजे। वेदः प्राचेतसादासीत् साक्षात् रामायणात् परा इति एकः श्लोकः अनुभवति। ममापि अत्र भागग्रहणार्थम् औचित्यमस्ति इति कृत्वा स च विषयः स्वीकृतः। अनन्तरं किं भवति, वयं सर्वत्र पूर्वं शृणुमः धर्मो रक्षति रक्षितः, किन्तु विशेषरूपेण तिरुमलतिरुपतिदेवस्थानपक्षतः सर्वत्र वृक्षो रक्षति रक्षितः इत्यस्ति। अन्यत्र कुत्रापि अस्ति वा न वा इति नाहं जाने, किन्तु विशेषरूपेण अत्र तिरुमलतिरुपतिदेवस्थानपक्षतः ग्रीनरी इत्युच्यते किल, तत् सर्वं हरितवनं। तद्वत्
नम इदमेव देवस्थानम् एतादृशं ध्येयवाक्यं तावत् स्वीकृतमिति अहं मन्ये तत्र भवन्तः प्रमाणम् अतः वृक्षविज्ञानं यद्भवति नाम वनस्पतिः इत्युच्यते वनस्पतिवैभवं वनस्पतिः नाम वनस्पतिशब्दस्य कोऽर्थः इति यदा वयं पश्यामः तस्मिन् समये शब्दकल्पद्रुमे इत्यादिषु वनस्य पतिः इत्यस्ति नाम पारस्परिकत्वात् सुप् इत्यादिकं भवति तत्र विना पुष्पं फलिद्रुमः इति एकं वाक्यमस्ति अपुष्पाः फलवन्तो ये ते वनस्पतयः स्मृताः वृक्षमात्रम् इत्यादिकमस्ति किन्तु अहं किं कृतवान् एवं नास्ति औपचारिकरूपेण एतदस्ति सर्वत्रापि वृक्षविज्ञानं यद्भवति वृक्षाणां तावत् कः उपयोगः अस्ति इत्यादिकम् अस्माभिः स्वीक्रियते चेत् किञ्चित् सम्यक् भवति इति कृत्वा रामायणे तावत् कुत्र कुत्र वृक्षाणां प्रस्तावः अस्ति इति किञ्चित् अहं तावत् परिश्रमं कृतवान् आदौ तावत् विक्रमाङ्गचरितमित्युच्यते तत्र छायाम् अन्यस्य कुर्वन्ति तिष्ठन्ति स्वयम् आतपे पराजयपरार्थाय वृक्षाः सत्पुरुषाः इत्यस्ति नव वृक्षाः सत्पुरुषाः के भवन्ति इति चेत् वयं जानीमः व्यक्तित्व विषये अनेकम् उक्तमस्ति एवं एतादृशरूपेण वृक्षाणां तावत् वैभवम् अस्माभिः ज्ञातुं शक्नुमः अन्यत्रापि अस्ति एकत्र प्राचीनकाव्येषु आचार्यः कदाचित् जानीयुः अहं न प्राप्तवान् तत्र दशकूपसमावापि दशवापि समोहृदः दशहृदसमपुत्रः दशपुत्रसमो द्रुमः इत्येवं रूपेण द्रुमस्य वृक्षस्य तरोः तावत् वैभवं तत्र कथितमस्ति प्रकृतिम् अवीक्षणं स्मरेत् इत्यादिरूपेण अस्ति अस्माकं भामिनी विलासे जगन्नाथपण्डितेन कृत भामिनी विलासे तावत् एकः श्लोकः अत्यन्तं रमणीयः श्लोकः अस्ति धत्ते वरं कुसुमपत्रफलावतीनां गर्भं यथा हरति शीतभवा रुजञ्च यो देहमर्पयति च अन्यसुखस्य हेतोः तस्मै वदाच्य गुरवे तरवे नमस्ते अत्यन्तं समीचीनः श्लोकः प्रातःकालपर्यन्तं महान् घर्मः अस्मिन् तावत् कदाचन मण्डपे उपवेष्टुं शक्यते वा न वा इत्यपि केषाञ्चन आसीत् संशयः किन्तु मध्याह्नकाले तावत् सच धर्मः शान्तः आसीत् प्रकृतिः अपि पुलकिता अस्ति अत्र वेदविश्वविद्यालये तत्र विश्ववैदिकविज्ञानसम्मेलनं चलति सर्वेषां मनांसि तावत् शीतलानि भवन्तु इति कृत्वा साक्षात् प्रकृतिः अपि अस्माकं कृते तावत् अनुग्रहं दत्तवती इति अहं चिन्तयामि भवन्तः चिन्तयन्ति वा इति अन्यः विषयः एतादृशरूपेण अत्र भामिनीविलासः श्लोकः अस्ति एवम् अहम् अन्यत्र न गच्छामि विभूषणं मौलमपण्डितानां किं भवति वेदेषु तावत् बहुधा अस्य विज्ञानस्य विषये तावत् चर्चितमस्ति तत्र अहं न गच्छामि वस्तुतः वृक्षः तावत् अस्माकं जीवनतत्त्वं भवति वृक्षान् विना अस्माकं प्राणाः न तिष्ठन्ति वृक्षाणां समाहारः एव महारण्यं भवति महारण्यानां सुरक्षा नाम वृक्षाणां सुरक्षा भवति इत्यादिकं सर्वमस्ति तत्र विशेषरूपेण अस्माभिः एकत्र गम्यते यदा भगवन्तं स्मरामः भगवत् स्मरण सन्दर्भे वृक्षाणामपि स्मरणं क्रियते नैमिषारण्यं वनरूपी जनार्दनः किल अतः तत्र भगवान् मूर्तिरूपेण नास्ति तत्र वनमेव तत्र साक्षात् तत्र भगवत् स्वरूपमित्येव तत्र सर्वे वदन्ति तादृशरूपेण अत्रापि किं भवति भगवानपि एकत्र साक्षात् निवासवृक्षः साधूनाम् इति एकः श्लोकः अस्ति साधूनां निवासवृक्षः भवति साक्षात्
भगवान् भवति इत्यस्ति। एवं अरण्यभूमिः सुमनोविलासिनी समस्त जीवप्रमदप्रदायिनी सुगन्धपूर्णानिलवारिधारिणी वनावली नौमि जगद्विमोहिनी इति वनावलिः या भवति तां तावत् वयं तत्र नमामः इति। प्रियाय च कान्त मनोविनोदिनी यथाम्बिका वा जगतां हितैषी प्रसूर्यता पुत्रवन प्रसादिनी तथा वनानि मनसा विनोदिनी इत्येवं रूपेण तत्र श्लोकः कृतः अस्ति। एवं भगवान् तावत् यदा चिन्तितवान् तस्मिन् समये साक्षात् भगवतः आज्ञया एव स्वलोकवृत्तान्तः यः भवति सः वृत्तान्तः भूलोके तावत् प्रतिष्ठितः। अत एव चन्द्रपूरामायणे भोजराजः ब्रवीति अथ सरसिजयोनेः आज्ञया रामवृत्तं करबदरसमानं प्रेक्ष्य दृष्ट्या प्रतीक्ष्य शुभम् अतनुतकाव्यं स्वालरामायणाख्यं मध्वयपरितेन मार्गदर्शी महर्षिः केवलं रूपेण अस्ति किल। तर्हि तादृशः महर्षिः वाल्मीकिः तस्य कथं वा वयं तावत् तं महर्षि विशेषेण कथं वा वयं नमामः चेत् तत्रापि एकः श्लोकः कूजन्तं रामरामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिगोकुलं। तत्रापि किमस्ति शाखाशब्दः कविताशाखा इत्यस्ति किल। एवं सर्वत्र वृक्षाणां प्रस्तावः विद्यते वृक्षान् विना कुत्रापि स्थितिरेव नास्ति इति स्पष्टतया उच्यते। ततश्च किं भवति आदौ तावत् रामायणे चित्रकूटपर्वतः चित्रकूटं गते नामे पुत्रशोकादुस्तथा सुभगः चित्रकूटोऽसौ इति चित्रकूटपर्वतस्य तावत् यदा प्रशंसां करोति तस्मिन् समये नाम चित्राणि कूटानि शृङ्गानि यस्य सः चित्रकूटः आदौ भरद्वाजाश्रमं गत्वा इत्युक्तप्रकारेण यदा रामः वनवासार्थं तावत् आज्ञप्तः तस्मिन् समये भरद्वाज आश्रमं गच्छति। ततः सः एव वदति अयं चित्रकूटः कथमस्ति कीदृशरूपेण विद्यते चेत् वदति नाम दशक्रोशैतस्तात् गिरिर्यत्र निवत्स्यसि महर्षिसेवितः पुण्यः सर्वतः सुखदर्शनः। पश्यतु यत्र वयं गच्छामः एते सर्वेपि नाम रामः लक्ष्मणः एवं सीता एते त्रयः अपि वनवासार्थं गच्छन्ति। वनवासेपि सुखं भवितुं शक्नोति वा इति चेत् यत्र यत्र वयं गच्छामः तत्र प्रशान्तं मनः अस्माकं भवेत्। अतः उक्तमस्ति महर्षिसेवितः महर्षिभिः सेवितः अयं पुण्यः नाम पर्वतः वा सर्वतः अपि अस्ति सुखदर्शनः इत्यादि। एवं गोलानुकूलानुचरितः वानरक्षनिषेवितः चित्रकूट इति ख्यातः गन्धमादनसन्निभः एवं उक्त्वा यावता चित्रकूटस्य नरः शृङ्गाणि अपेक्षते कल्याणानि समाधत्ते न पापे कुरुते पुनः। पश्यतु अस्माकं पापं प्रज्ञां नाशयति क्रियमाणं पुनः पुनः इत्यस्ति किल। अत्र चित्रकूटपर्वतदर्शनेन यद्यपि अस्माकं मनांसि तावत् शान्तानि भवन्ति किन्तु पापनाशकः अयं चित्रकूटपर्वतः कल्याणानि समाधत्ते न पापे कुरुते मनः। विषयस्तत्र बहवः विहृत्य शरदां शतं तपसा दिनमारूढाः कपालशिरसा सह नाम ये तावत् स्थलबहिर्नाः नाम ये तावत् तपः कुर्वन्ति ते अनन्तरं कपालशिरसा सह दिनमारूढाः इत्यादिकम् अक्षरादिमार्गेण
भवन्तः प्रविविक्तमहं मन्ये तं वासं भवतः सुखम् इह वा वनवासाय अस्य राम मया सह केचन अपृच्छन्ते भोः रामायणं किं साहित्यकालाय वा अन्येषां नास्ति वा इति मया उक्तं भोः रामायणं सर्वेषामस्ति किन्तु साहित्यकाः ये भवन्ति ते तैः तावत् रामायणस्य कथां लिखन्ति चेत् तत्र तावत् वक्रोक्तिः अधिकरूपेण भवति अत्रापि एतादृशरूपेण चित्रकूटपर्वतस्य तावत् उक्तवान् एवं वासमौपयिकं मन्ये तव राम महाबल नानानगगणोपेतः किन्नर उलगसेवितः मयूरनादाविदुः गजराजनिषेवितः गम्यतां भवतां शीलः चित्रकूटस्य विश्वतः पुण्यश्च रमणीयश्च बहुमूलफलायिनः इत्येवं रूपेण चित्रकूटस्य तावत् वैभवं वर्णयति अयम् अत्र अस्माभिः एकः विषयः द्रष्टव्यः सीता रामेण सह आगतवती किन्तु सीतायाः विषये काचित् आज्ञा नासीत् भवती गच्छतु रामेण लक्ष्मणस्यापि नासीत् आज्ञा किन्तु यदा तावत् रामः सीतायाः सविधे भवती अत्रैव राज्यभोगान् भुङ्क्ष्व इत्यादिकम् उक्तवान् तदानीं सा न स्वर्गसुखं भवती अत्र अनुभवतु इति उक्तवान् तदानीं सीता उक्तवती अरे यत्र तावत् भवान् अस्ति तदेव मम स एव मम स्वर्गः भवति भवान् यत्र न भवति सः नरकतुल्यः इत्यादिकम् उक्तवान् अत्र पश्यन्तु भवन्तः यदा एते सर्वेपि चित्रकूटं प्रविष्टवन्तः पश्यन्तु सीता प्रार्थनां करोति कमुद्दिश्य प्रार्थनां करोति इति चेत् ते तीर्णाः नवमुत्सृज्य प्रस्थाय यमुनावनात् श्यामं न्यग्रोधमासेतुः शीतलं हरितच्छलं न्यग्रोधं तमुपागम्य वैदेही वाक्यमब्रवीत् नमस्तेऽस्तु महावृक्ष पारयेत् मे मतिर्मतं कौसल्याञ्चैव पश्येयं सुमित्रां च यशस्विनी इति सीताञ्जलिं कृत्वा पर्यगच्छत् वनस्पति अत्र वनस्पतिशब्दः विशेषरूपेण प्रयुक्तः अस्ति तत्र अस्माकं मित्रमणिः जटिपाल महोदयः आगतः तस्मै वन्दनानि इयं सीता यदा तत्र चित्रकूटं प्रविष्टवती तदानीं न्यग्रोधवृक्षं तावत् नमस्करोति तत्र एवं शब्दं सा तावत् वदति न्यग्रो नमस्तेऽस्तु महावृक्ष पारयेत् मे पतिः व्रतं मम 14 वर्षाणि यावत् कथञ्चित् तत्र तत्र वनवासः आगतः अस्य व्रतस्य तावत् पालनं करणीयं सर्वत्रापि मम निर्विघ्नरूपेण व्रतस्य पालनं करणीयमस्ति अतः यं पृच्छति सीता कं पृच्छति मनुष्यत्वमपि न पृच्छति कस्य सविधे प्रार्थनां करोति इति चेत् न्यग्रोधवृक्षसविधे प्रार्थनां करोति नमस्तेऽस्तु महावृक्ष पारयेत् मे पतिव्रतं कौसल्याञ्चैव पश्येयं सुमित्रां च यशस्विनी इति सीता अञ्जलिं कृत्वा सीताञ्जलिं कृत्वा पर्यगच्छत् वनस्पतिम् इति वनस्पतिशब्दप्रयोगः विद्यते एवं रामः अपि यद्यत् फलं प्रार्थयते पुष्पं वा जनकात्मजा तत्तत् प्रदत्या वैदेह्याः यत्रास्य रमते मनः इत्यादि उक्त्वा एकैकं पादपं पुष्पं लतां वा पुष्पशालिनी अदृष्टपूर्वां पश्यन्ति रामं पप्रच्छ सा मला रमणीयां कुपितां पादपान् कुसुमोत्कटां सीतावदनसंलब्ध आनयामास लक्ष्मणः इति चित्रकूटस्य विषये तावत् एवं रूपेण प्रस्तावः कृतः अनन्तरं ततः दण्डकारण्यं प्रविश्यतु महारण्यम् इति उक्तवान् कविः वाल्मीकिः प्रविश्यतु महारण्यं दण्डकारण्यम् आत्मवान्
ददर्श रामो दुर्दर्शः तापसाश्रममण्डलम् इति पदप्रयोगः भवति। नाम अनेक तापस आश्रमाणां तावत् दर्शनं सः अकरोत्। शरण्यं सर्वभूतानां इत्यादिकम् उक्त्वा मृगैः बहुभिराकीर्णं पक्षिसङ्गैः समावृतं पूजितं च पनृतं च नित्य अप्सरसाङ्गणैः विशाले अग्निशरणैः श्रीपाण्डैः अजनैः कुशैः इत्यादिकमस्ति। तत्र पुण्यैश्चर्यताः इत्यादिकम् उक्त्वा यदा दण्डकारण्यं प्राविशत् तदानीं तादृशं परिसरं वीक्ष्य सर्वदा मे सीता तावत् रक्षणीया इति कृत्वा तस्य रामभद्रस्य तावत् धनुषि बाणः सर्वदा अत्र सदृष्ट्वा राघवः श्रीमान् तापसाश्रममण्डलम् अभ्यगच्छन् महातेजाः विजयं कृत्वा महद्धनुः नाम किं भवति? अरे एतादृशेषु परिसरेषु तत्र वयं सर्वेपि स्मः। इतः परमत्र कुत्रापि क्रीडमुखानां सञ्चारः एव न भवति इति कृत्वा सः ततः तावत् मूलं पुष्पं फलं वन्यम् आश्रमं च महात्मनः इत्यादि उक्त्वा ततः परं किं जातं दण्डकारण्यात् पञ्चवटीं प्राविशत्। पञ्चानां वटानां समाहारः पञ्चवटीति अस्माभिः बहुधा श्रूयते। नाम अश्वत्थबिल्ववृक्षश्च पटगात्री अशोकम् इत्यादिरूपेण तत्र एतेषां वटानां समाहारः अस्ति। अश्वत्थं स्थापयेत् प्राचि बिल्वमुत्तरभागतः पटं पश्चिमभागे तु धात्री दक्षिणतस्ततः अशोकं वह्निभिः स्थाप्य तपस्यार्थं सुरेश्वरी इति रूपेण एतेषां वटानां तावत् स्थितिः तासु दिक्षु भवति इति तत्र तावत् कृत्वा अयमपि अत्यन्तं समीचीनः प्रदेशः। स हि रम्यो वनरुक्तेषु मैथिली तत्र अंसिते इत्यादिम् उक्त्वा साक्षात् अगस्त्यः वदति इतो द्वियोजनेकाद बहुमूलफलोदकः देशो बहुमूलः श्रीमान् पञ्चवट्यभिविश्रुतः इत्यादिकम् उक्त्वा अत्यन्तं समीचीनः सः आश्रमप्रदेशः इत्यादिकम् उक्त्वा यतोहि बहवः विषयाः सन्ति आचार्यैः गन्तव्यः जाने एतादृशरूपेण एवं सप्त सालवृक्षपञ्जरम् अत्र वैष्णवसम्प्रदाये कश्चन विशेषः उक्तः। यदा सुग्रीवः रामस्य विषये शङ्कितः आसीत् तदानीम् अस्य नाम अयं वस्तुतः श्रीरूपवान् अवा इत्यत्र संशयः आसीत्। अतः सः चिन्तितवान् सालवृक्षाणां तावत् भञ्जनं करोतु इत्युक्तवान्। वस्तुतः सालवृक्षाः एकदैव न भवन्ति, एकस्यां पङ्क्तौ न भवन्ति। नाम इतस्ततः भवति चिञ्चाके गच्छति। एकेन इषुणा एकेन बाणेन सप्तानां वृक्षाणां कथं तावत् भञ्जनं भवेत् इति कृत्वा तत्र व्याख्यानमस्ति। लक्ष्मणः अस्ति किल, स च लक्ष्मणः वैष्णवसम्प्रदायानुसारं सः आदिशेषावतारः। अतः लक्ष्मणम् अपश्यत् रामभद्रः, अरे कथं वा भञ्जनं करणीयम्, आहिरेव अहेः पादान्। यदा तावत् सर्पस्य नाम पादः भवति किल, तत्र वयं पादं स्थापयामश्चेत् सः एकदा भवति, नाम तस्य इतस्ततः गतिर्न भवति इति अस्ति। अतः लक्ष्मणः तादृशरूपेण कृतवान् इति कृत्वा रामः तस्मिन् समये सप्तसालवृक्षभञ्जनं कृतवान् इति व्याख्यानम्। एतादृशरूपेण नूतनं व्याख्यानं नाम अस्ति, नाम कदाचित् विनोदार्थं वा प्रामाणिकं वा इति अस्ति। एतादृशरूपेण एवमेव अन्यः एकः विषयः अस्ति। सुग्रीवः वालिना सम्यक् ताडितः। किमर्थं ताडितः इति चेत् सुग्रीवः भागवतप्रचारम् अकरोत्।
नाम यदा रामभद्रः सुग्रीवेण सह सख्यं प्राप्तवान् अग्निसाक्षिरूपेण सुग्रीवः रामस्य कृते आसनं दत्तवान् किन्तु लक्ष्मणस्य कृते आसनं न दत्तवान् हनुमान् अपश्यत् लक्ष्मणः सः कोपोद्रिक्तः भवति एवं पश्यत् हनुमान् झटिति ज्ञात्वा तत्र अस्ति श्लोकः अस्ति तत्रैव विद्यमानस्य चन्दनवृक्षस्य भञ्जनं कृत्वा सपत्नेन तस्य कृते आसनं दत्तवान् किमर्थं नाम अयम् आदिशेषावतारः भवति सर्वः सर्वदापि चन्दनवृक्षम् आश्रित्य तिष्ठति इति कृत्वा एवं रूपेण अस्ति एतादृशरूपेण बहवः तत्र विषयाः विद्यन्ते सम्प्रदायानुसारं भगवान् अपि वृक्ष नाम श्री विष्णुचित्तकुलनन्दन कल्पवल्ली श्री रंगराज हरिचंदन योगदृश्य रंगनाथं तावत् हरिचंदन रूपेण तत्र आचार्याः अन्यत्र वैष्णव सम्प्रदायानुसारं साक्षात् भगवन्तम् एतादृशरूपेण तत्र उक्तवन्तः नाम एतादृश सन्दर्भाः बहवः तत्र सन्ति प्रायः 184 वृक्षाः रामायणे तावत् विषये प्रस्तुताः सन्ति तदपि अस्माभिः तत्र सैन्टिफिक् रूपेण अपि अस्माभिः तत्र स्वीकृतमस्ति अन्ते एकादशम् अवकाशं दत्तवद्भ्यः समयः अतीतः 6 जातमिति एकादशम् अवकाशं दत्तवद्भ्यः अस्माकं तत्र गुरुवर्येभ्यः एवं भ्रातृभ्यः आचार्य राणी सदाशिवमूर्तिमहोदयेभ्यः अहं हार्दं धन्यवादं व्याहरामि एवमेव बहवः अत्र समागताः सन्ति तत्र किं भवति आचार्यैः उक्तं 20 दिनेषु एतेषां पत्राणां तावत् प्रकाशनं भविष्यति इति पूर्वम् उक्तवन्तः तस्मिन् समये किञ्चित् इतोपि प्रामाणिकरूपेण वयं तावत् पत्रं दद्मः एवं वंशी गणपाठेन तेपि साक्षात् वेदमूर्तयः भवन्ति ते तान् सर्वदा फेस्बुक् मध्ये पश्यामः अद्य रात्रौ पश्यामि कदाचित् ते कुत्र सन्ति इति तत्र स्थापयन्ति एवम् अस्माकं मित्रमणयः आचार्यः विरूपाक्षचण्डीपालमहोदयः वेदविषये तावत् तत्र महान्तं श्रमम् अनुभूय सर्वत्रापि प्रसारं कुर्वन्तः इति विराजन्ते एवम् उज्जयिनीतः आगतः श्री विजयकुमार महोदयः सर्वेपि कुलपतयः एव अत्र विराजन्ते एवं वेदमूर्तयः विराजन्ते सर्वेभ्यः मदीयं धन्यवादं व्याहृत्य एतौ द्वावपि अत्यन्तं समीचीनतया पत्रप्रस्तावं कृतवन्तौ इति भवन्तः एव अक्षिसात् कृतवन्तः इति कृत्वा तयोः महोदयोः अपि अभिनन्दनानि प्रदाय विरमामि।